भवत्प्रभावौ अविदुराः हि गोपाः तरुप्रभादादिगम् अत्र गोष्ठे अहेतुम् उल्पादगणं विशङ्क्य प्रयातुम् अन्यत्र मनः विधेनुः भवत्प्रभावा विदुरा हि गोपा तरुप्रभादादिगमत्र गोष्ठे अहेतुमुल्पादगणं विशङ्क्य प्रयातुमन्यत्र मनो विधेनु तत्र उपनन्द अभिद गोपवर्यः जगौ भवत् प्रेरणया एव नूनम् इदः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजति इति तत्रोपनन्दाभिदगोपवर्यो जगौ भवत्प्रेरणयैव नूनम् इद प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति बृहद्वनं तद् गलु नन्दमुख्याः विदाय गौष्ठीनम् अधक्षणेन त्वद् अन्विद त्वद् जननी निविष्टा गरिष्ठयान अनुगताः विजेलुः बृहद्वनं तद्गलु नन्दमुख्या विदाय गौष्ठीनमधक्षणेन त्वदन्विद त्वज्जननी निविष्ट गरिष्ठयानानुगता विजेलु अनो मनोज्ञध्वनि धेनुपाळि गुर प्रणाद अन्तरतः वधूभिः भवद् विनोद आलपित अक्षराणि प्रबीय न अज्ञायत मार्गधैर्यम् अनो मनोज्ञध्वनिधेनुपाळि गुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रबीय न अज्ञायत मार्गधैर्यम् निरीक्ष्य वृन्दावनम् ईश नन्दद प्रसून कुन्द प्रमुग द्रुमौगम् अमोद अदाह शाद्वल सान्द्रलक्ष्म्या हरिन्मणि कुट्टिम पुष्टशोभम् निरीक्ष्य वृन्दावनमीश नन्द प्रसून कुन्द प्रमुगद्रुमौगम् अमोददा शाद्वल सान्द्रलक्ष्म्या हरिन्मणि कुट्टिम पुष्टशोभम् नवाग निर्व्यूढ निवासभेदेषु अशेषगोपेषु सुगासितेषु वनश्रियं गोपकिशोरपाळि विमिश्रितः पर्यग अलोकदाः त्वम् नवागनिर्व्यूढनिवासभेदेषु अशेषगोपेषु सुगासितेषु वनश्रियं गोपकिशोरपाळि विमिश्रितपर्यकलोकदास्तुम् अराळमार्ग आगद निर्मलापां मराळ कूजाकृत नर्मलापां निरन्तर स्मेर सरोजवक्त्रां कलिन्दकन्यां समलोकयः त्वम् अराळमार्गागद निर्मलापां मराळकूजाकृतनर्मलापां निरन्तर स्मेर सरोजवक्त्रां कलिन्दकन्यां समलोकयस्तुम् मयूर केकाशदलोपनीयं मयूग मालाशबलं मणीनां विरिञ्ज लोकस्पृशम् उच्चशृङ्गैः
गिरिं च गोवर्धनम् ऐक्षदाः त्वं मयूरकेकाशदलोभनीयं मयूगमालाशबलं मणीनां विरिञ्जलोकस्पृशमुच्चशृङ्गै गिरिं च गोवर्धनमैक्षदास्तुं समं ततः गोपकुमारकैः त्वं समन्ततः यत्र वनान्तम् आगाः ततः तां कुटिलाम् अपश्यः कलिन्दजां राघवतीम् इव एकाम् समं ततो गोपकुमारकैस्त्वं समन्ततो यत्र वनान्तमाग ततस्ततस्तां कुटिलामपश्य कलिन्दजां राघवतीमिवैकाम् तदाविदे अस्मिन् विपिने पशव्ये समुत्सुकः वत्सगणप्रचारे चरन् स रामः अद कुमारकैः त्वं समीर गेहादिव पाहिरोगात् तदाविदेऽस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् स रामोद कुमारकैस्त्वं समीर गेहादिव पाहिरोगात्।